समज्जाते तं प्रतनता अयं वेदशिं चित्रं देवानां तं प्रतानता पूर्वता वशेवते मथा ज्येष्ठता तिं प्रयशति गुं सर्विदं प्रतीचिनं वृजनं दोहसे धुमवाशोदयन्तमन्विराशु वृदसे अयं वेदशः चोदयत प्रसन्नगर्भा ज्योतिर्जरायोरजसो विमाने मम पावंशं रमेषु रसशिशुन विप्रामतिविरन्ति चित्रं देवां न मुदुगरीनिकं गरुषुमित्रस्य वरुणस्य अग्रे आप्राकाभा पृथ्वीमन्तरिक्षगुं सूर्यः आत्मा जगतसदश्चतुर आनो इन्द्रवेदे विदधे सुचसति विश्वावानर सविता देव एतु अपेयाथा युवानो मस्तसदनो विश्वं जगद विवित्वे मनीषा यज्ञं कच्छववत्रं नबुधा अभिसूर्य सर्वं तदिन्द्रदेवशे तरिणं विश्वदृशातो ज्योतिषकृतसूर्य विश्ववां भासितोरचनम् ॐ तत्सूर्यसदेवः त्वं तन्मितं मध्या तारे विदितं गुंसजावार्यदेव युक्तिहरितं सदस्तादात्रीवाय सकलशेषे तस्मै तन्मित्रस्य वरुणस्य वीकचे सूर्यो रूपं गृह्णते लोयसरूपते अनन्तः मन्यत्रशूदस्य पाजः कृष्णः मन्यतदर्पिषवर्णति ब्रह्मा असि सूर्यवडादित्यं महासि महतसुगतो महिमा पुनश्चते तदेवः महासि बलसूर्यश्रवासः महासि सत्रादेव महासि महानां देवानां सूर्यपुरोहितो विभूज्योतिरदाभ्यक्षयान् देव सूर्यं विश्वेदेन्द्रस्य वसूर्यजाते जन्मानो जसा प्रतिभागं नदीति सवितारतनो देवायाति भुवनानि पश्यतः ॐ हरि ओम बाहुभ्यामुदते नमायते रुद्रशिवा तनूरघोरा पापनाशिनी तत्यानुसत्तशन्तमया गिरि शतनविचक्तः शिहयर्विश्वङ्गिरे शक्तहस्ते विश्वदे शिवां गायत्रता कुर्माहि पुंसिः पुरुषः जागतः शिवेन वचसा त्वगृच्छा बदामसि यथा रसविजं जगद्यज्ञं गुगं सुमनासत अद्य वोच दधिभक्ता प्रथमो दैव्यो विशकैश्च सर्वास्त्र जप्ययन्तस्य वार्षजातु धान्यो अधिराची परासु असोयास्तमग्रो अरुणः उत बभ्रु सुमङ्गलः ये चेन गुंरुद्रावितो दिक्षु श्रितः सहसाख्यो अवैषा गुं हे भीमे असोयोग समपति नीलग्रीवो विलोहित तेन गोपालस्य नन्दशन्यसहाय तदष्टो प्रदयातिनः नमस्तु नीलग्रीवाय सहसाख्यमनीषु यथो ये अस्य तथावानो अहं तेभ्यो अकलं नमः प्रमुच्य धनवत्सतं मुखोयो रात्रिनायोरुजयाम्यतायश्चेहसं वैशवः परातः भावोभोग विजव्यं धनुकृपादिनी विशल्यो बाणमाउत अनेशनधनुशतवगुं सहस्राख्यसते विषेदोलीशसाल्यानां मुखशिवो न सुमनः नमस्तायुत्थानताय दृष्टवे वायन्ते नमो बाहुभ्यां तन्वरे मानो महान्तमुतमानो अर्वकमानो क्षुरत्तो मानाचिरमः मानो भरिपितरं मोतं मातरं माना प्रियमस्तन्तो रुद्रऋषिय मानस्तो कीर्तने मानवायुषी मानघोषमानो अश्वेषुरीरिषः मानो वीरानुद्रमामिनो वलीरविषमन्तः सद्मितत्वाहवामहे नमो हिरण्यहवाहुवे सेनान्ये दिशं च पते नमो नमो वृक्षवे हरिगे शम्य पशूनां पते नमो नमो शशविद्याराय तुलसीमते पथिनां पते नमो नमो हरिघोषाभ्ये विघ्ने सुष्ठानां पते नमो नमो वशुल्लावावयाजने आनानां पते नमो नमो भवस्य हैत्य जगतां पते नमो नमो रुद्रायतायने कीत्राणां पते नमो नमो सूत्यायक्यमानानां पते नमो नमो लोकसाय इसापते वृक्षां पते नमो नमो भुवन्तरेवाय विस्तादयोषधीनां नमो नमो विस्पद्भ्यो जागृतश्चयो नमो नमो शान्येभ्यो असीनेभ्यश्च नमो नमो पृष्ठदेभ्यो धावश्च नमो नमो साभ्य सभापतिभ्यश्च नमो नमो शिवेन अस्मद्वदव नमो नमो भयादीनभ्यो विदीर्णभ्यश्च नमो नमो भावश्च हतिभ्यश्च वच्चो नमो नमो गणेभ्यो गणपतेभ्यो नमो नमो व्रतेभ्यो भ्रातृपतेभ्यो शवो नमो नमो व्रतेभ्यो व्रतसपतेभ्यश्च नमो नमो बिलरूपेभ्यो विश्वैभ्यो नमो नमो सेनाभ्य सेनानिभ्यश्च नमो नमो ऋतेभ्यो अरितेभ्यो नमो नमो चित्रं सङ्गृहीतं नमो नमो मन्त्रभ्यो अरुकेभ्यश्च नमः नमः स्वतत्यभ्यो रथकाय च नमो नीलग्रीवाय च शीतकण्ठाय च गिरिदिव्यने च व्युक्तकेशाय च नमः सहस्राख्य शब्दध्वनेन नमो गृच्छाय च क्षितिविष्टाय च नमो मीनुष्टमाय च वैष्णव च नमो हस्वाय च वामाननाय च नमो बृहते च वीरसे च नमो वृद्धाय च साप्रते च नमो अगन्याय